पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ वन्दे पार्वती परमेश्वरौ। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। अस्तु, धन्यवादः। आगच्छन्तु ध्येयमन्त्रः। ध्येयमन्त्रं पठामः। आगच्छन्तु। कोऽपि ध्येयमन्त्रं गातुं शक्नोति वा? अहं गायामि आं महोदय। गायन्तु। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। संस्कृतमातरं वन्दे संस्कृतमातरम्। अस्तु, धन्यवादः। धन्यवादः महोदय। आगच्छन्तु। सुप्रभातं महोदय। सुप्रभातम्। अस्माकं सम्भाषणाभ्यासम् आरम्भं कुर्मः। अस्तु, प्रप्रथमं तु अहं किमपि न चिन्तितवान् आसीत्, किन्तु इदानीमेव सम्प्रति किञ्चित् चिन्तितवान्। अस्माकं संस्कृतवाङ्मय विषये किञ्चित् वदामि इति। भवन्तः सर्वे तु जानन्ति एव, संस्कृतवाङ्मयस्य प्रारम्भं कुत्र अभवत् जानाति वा? न जानामि। अस्तु, वेदाः। वेदाः इति पदस्य अर्थं किं? वेद इति पदस्य अर्थं जानाति वा? अस्तु,
वेद इत्युक्ते यत् ज्ञातव्यम् इति वेदः। विद् इति धातुरूपमस्ति। विद् धातुरूपस्य उद्भवस्य पदस्य रूपमस्ति वेदम् इति। अस्तु, अत्र अपरनाममपि अस्ति। वेदः इति श्रुतयः इति। श्रुति कारणं किम्? श्रोतव्यम् इति श्रोतव्यम् एव। श्रवणमाध्यमेन एव वयं वेदानां विषये ज्ञानं प्राप्तवन्तः। अस्तु, एवं चेत् कः श्रवणकार्यं कः कृतवान् इति प्रश्नः। कः श्रावितवान्? कर्णाः श्रावितवान्। न, कर्णाः नास्ति, अत्र परमात्मा इति। अस्तु, युगात् आरम्भे परमात्मा श्रावितवान्, उक्तवान्, परमात्मा उक्तवान्। तदनन्तरं तु कुत्रापि लिखितं नास्ति। वेदाः तु कुत्रापि लिखितं नास्ति, श्रवणम् एव भवति। अस्माकं गुरुपरम्परा इति। गुरुपरम्परा इत्युक्ते गुरुः तिष्ठति, सः वदति, उक्त्वा उक्त्वा अग्रे गच्छति। अस्तु, अनन्तरं कति वेदाः सन्ति? वेदचतुष्टयम् अस्ति। चत्वारः। उत्तमं, चत्वारः वेदाः सन्ति, नो चेत् वेदचतुष्टयम्। अस्तु, अत्र प्रप्रथमवेदं किम्? ऋग्वेदम्। उत्तमं, ऋग्वेदः इति। ऋग्वेद। ऋक् इत्युक्ते अर्थं किम्? मन्त्रमेव। ऋक् इत्युक्ते प्रार्थना इति। ऋक् इत्युक्ते प्रार्थना इति। एतदस्ति प्रप्रथमम्। अस्तु, चत्वारः वेदाः ऋग् यजुर् साम अथर्ववेदाः, नो चेत् अथर्वण वेदाः। अस्तु, ऋक् इति प्रार्थना। अनन्तरं यजुर्वेदः। यजुर्वेदः अर्थं किम्? संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्। यज्ञः इति। प्रप्रथमं तु प्रार्थना विषये, यजुर्वेदः जीवन विधान विषये, कार्य विषये, अतः यजुर्वेदः। तदनन्तरमस्ति सामवेदः। सामवेदः इत्युक्ते सामः गानम् इति। अतः एव किं भवति, अस्माकं पुरोहिताः यदा मन्त्राणि पठन्ति, विवाहसमये वा उपनयनसमये वा श्राद्धसमये वा मन्त्राणि पठन्ति, ते तानि मन्त्राणि सम्यक्तया सङ्गीतं इव भवन्ति। तानि सर्वाणि मन्त्राणि सामवेदतः आगच्छन्ति। तदनन्तरम् अन्तिमं वेदमस्ति अथर्वणवेदः इति। अथर्वण वेदे किमस्ति जानाति वा?
आयुर्वेदम् अथर्वणवेदे आयुर्वेदमस्ति वा? अस्ति। आयुर्वेदम् इत्यादि विवराणि सन्ति। अस्तु, अनन्तरं वेदान्तम् इति वदन्ति। वेदान्तं किमस्ति? अत्र वेदान्तं पदस्य अर्थं किं? वेदस्य अन्ते यत् अस्ति तत् वेदान्तम् इति। वेदस्य अन्ते किमस्ति? व्याकरणम् उपनिषदः। उपनिषदः सन्ति। वेदस्य अन्ते उपनिषदः सन्ति। अतः वेदान्तम् इत्युक्ते उपनिषदः इति। अनन्तरं अन्य भागत्रयमपि अस्ति। प्रत्येकस्य वेदस्य भागचतुष्टयं भवति। प्रत्येकस्य वेदस्य अन्तिमभागमस्ति उपनिषत्। अस्तु, अन्य भागः अहं न स्मरामि, कोऽपि जानाति वा? ब्राह्मणकम् आरण्यकं सत्यं, ఇంకొకటి గుర్తులేదు. ब्राह्मणकम् आरण्यकम् अन्यदपि अस्ति, तृतीयं, चतुर्थम् उपनिषदः। अस्तु, अत्र तदनन्तरं वेदाङ्गानि अपि सन्ति। वेदाङ्गानि जानाति वा? वेदस्य अङ्गानि, अङ्गम् इत्युक्ते भागम्। अत्र अङ्गमस्ति, अङ्गमस्ति, सर्वं शरीरस्य अङ्गानि। वेदस्य अङ्गानि अपि सन्ति। महोदय, मम नाम नाराव। वेदाङ्गास शिक्षा, व्याकरणं, छन्दस्सु, वैदिक निघण्टुः, निरुक्तं, ज्योतिषम् इति अस्ति। आं महोदय, वेदाङ्गानि षष्ठानि सन्ति। षट् वेदाङ्गानि सन्ति। अस्तु, वेदाङ्गानां आवश्यकता किम्? कारणं किम्? अस्तु, कारणं यदस्ति चिन्तयन्तु। प्रप्रथमं शिक्षा इति। शिक्षा पदस्य अर्थं किम्? शिक्षणं। शिक्षणम्। उत्तमम्, उच्चारणं। शिक्षणं। शिक्षणम् इत्युक्ते वेदानां शिक्षणम्। अत्र वेदानां मन्त्राणि सन्ति। मन्त्राणां पठनं कथं करणीयम् इत्युक्ते उच्चारणं कथं करणीयम् इति शिक्षा इति। तदनन्तरमस्ति छन्दस्। छन्दस् इत्युक्ते किं भवति? मन्त्राणां सौन्दर्यता आगच्छति। सौन्दर्यता कथम् आगच्छति? अत्र पदप्रयोगकारणात् सौन्दर्यम् आगच्छति। अतः छन्दस् इत्युक्ते चन्द्रमा अस्ति, चन्द्रमायाः सौन्दर्यमस्ति। छन्दस् अपि वेदमन्त्राणां विषये सौन्दर्यं ददाति। अतः छन्दस्, छन्दोशास्त्रम् इति भवति। अत्र आश्चर्यकरविषयमस्ति। इदानीन्तनकाले जनाः किं वदन्ति? संस्कृतभाषा सङ्गणकयन्त्रस्य कृते समीचीनं भवति इति। न, सत्यं नास्ति। अस्तु, किन्तु सङ्गणकयन्त्रं कथं कार्यं करोति? बैनरी इति वदन्ति। बैनरी इत्युक्ते 0 and 1 कार्यं करोति। अत्र छन्दस् इत्युक्ते अत्र गुरु लघु इति भवति। एतदपि 0 and 1। छन्दोशास्त्रम् अग्रे अग्रे पठामः चेत् सः सम्पूर्णरूपेण ददाति।
లఘువు గురువు, లఘువు లఘువు, లఘువు గురువు, గురువు లఘువు, గురువు గురువు. Combination, 4 combinations possible. Then laghu laghu guru. Then there are so much of combinations possible. మన తెలుగులో కనుక యమాత రాజవాహన తలగం Computer yat sankhyaam upayogam krutva karyam karoti 0 and 1. Etattu छंदो शास्त्रमेव. छंदो शास्त्रे सर्वम् अस्ति. छंदो शास्त्रे तु सर्वाणि संभवानि तत्र दत्तमस्ति. मात्रात्रयम् अस्ति, चतुष्टयम् अस्ति चेत् कति संभावितानि इति, possibilities, permutations and combinations इति अपि छन्दोशास्त्रे अस्ति. अस्तु, एवमेव अन्य वेदाङ्गानि अपि. अस्तु, अनन्तरं वेदाः तु श्रुतयः, श्रवणमाध्यमेन एव. अस्तु, एवमेव अत्र व्याख्यानं नास्ति. सत्यं वद, धर्मं चर, अत्र व्याख्यानं नास्ति. जनाः तु पठन्ति एव, किन्तु अवगन्तुं न शक्नुवन्ति. सत्यं वद, अस्तु सत्यं वद. अत्र किञ्चित् दृढतया व्याख्यानं दातव्यं. कथं दातव्यम् इति व्यासः, प्रप्रथमं तु व्यासः, वेदव्यासः वेदानां पृथक्करणं कृतवान्. ऋग्वेदं, यजुर्वेदं, सामवेदं, अथर्वणवेदम् इति पृथक्करणं कृतवान् प्रप्रथमं तु. तदनन्तरं सः चिन्तितवान्, वेदानाम् अर्थम् अवगन्तुं किञ्चित् जनानां प्रति कष्टं भवति. अतः किं कुर्मः, पुराणानां लेखनम् आवश्यकम् इति. कति पुराणानि सन्ति? 18 पुराणानि सन्ति. 18 पुराणानि सन्ति. सः लिखितवान्. अत्र पुराणानां विषये तु कथारूपेण लिखितवान्. एतानि सर्वाणि सत्यं नास्ति इति वदन्ति, कथारूपेण. अत्र सत्यं वद, महाराजा हरिश्चन्द्रः आसीत् इति, धर्मं चर, अत्र बहवः कथाः सन्ति. अत्र एवमेव पुराणानि. अस्तु, तदनन्तरं सः भागवतपुराणमपि लिखितवान्. अन्ते भागवतपुराणमपि सः लिखितवान्. अस्तु, अनन्तरं अस्माकं वाङ्मये इतिहासः इति अस्ति. इतिहासानि कानि? प्रप्रथमम्, इतिहासः इति पदस्य अर्थं किम्? ఇది ఇలాగే జరిగింది అని చెప్పడం. इतिहासम् महोदय, इतिहासम् एवम् अभवत् खलु. इतिहासम् इति अभवत् इति. अस्तु, तत्र इतिहासरूपेण किमस्ति? कानि कानि सन्ति? మహాభారతం, महाभारतम् महोदय. महाभारतं, श्रीमद् रामायणम् इत्यादि. अस्तु, अत्र वेदचतुष्टयमस्ति. अत्र पञ्चमं वेदमपि अस्ति. महाभारतमेव पञ्चमं वेदं महोदय. उत्तमं, महाभारतम् एव पञ्चमं वेदं. कारणं किं? वेदानां सम्पूर्ण ज्ञानं महाभारते अस्ति. रामायणं पश्यतु, अत्र तु रामः महापुरुषः, रावणः दुष्टपुरुषः, आञ्जनेयः भक्तः, सीता धर्मपत्नी, एवमेव. किन्तु महाभारते पश्यन्तु,
एकैकस्य जीवनं स्वीकुर्मः चेत् एकमेकं कथा एव, एका कथा एव भवति। अत्र महाभारते बृहत् वेदानां सारं भगवद्गीता महा इतिहासे अस्ति। अतः भारतम् इति पञ्चमवेदम् इति। भक्तिमार्गसूचकमस्ति भागवतपुराणम् अस्तु। अनन्तरं वेदानां सारं, पुराणानां सारं, इतिहासानां सारं सर्वं एकस्मिन् ग्रन्थे एव, भगवद्गीते अस्ति भगवद्गीतायां, भगवद्गीतायां भगवद्गीता पुस्तके अस्ति इति अस्माकं वाङ्मयम्। अतः अहम् अद्य एव पठितवान् आसीत्। एकादशोऽध्याये 55 श्लोकः अस्ति। 55 श्लोके एव भगवद्गीता सारमस्ति इति। सम्पूर्ण भगवद्गीतायाः सारः तत्र अस्ति। अर्थम् इत्युक्ते एकस्मिन् श्लोके एव वेदानां सारमस्ति, सम्पूर्ण पुराणानां सारमस्ति, इतिहासानां सारमस्ति, भगवद्गीतायाः सारमपि अस्ति इति एकस्मिन् श्लोके एव। अत्र तस्मिन् श्लोके परमात्मा किं वदति एकवारं वदामि। मत्कर्म कृत् मत्परमः मद्भक्तः संगवर्जितः निर्वैरः सर्वभूतेषु इति पंच किं वदामः, पंचविध साधनानि इति अहं वदामि। पंचसाधनानि अनुसरामः चेत् सम्यक्। वेदानां पठनं न आवश्यकं, पुराणानां पठनं न आवश्यकं, भगवद्गीतायाः पठनमपि न आवश्यकम् इति वदति। अत्र किं वदति? मत्कर्म कृत्। एतत्तु बृहत् एव। मत्कर्म, मत् मम कारणतः एव कर्म करोतु। किमपि लघुकर्म वा बृहत्कर्म वा यज्ञं वा किमपि दैनिकपूजा वा किमपि करोतु, किन्तु मत् मम कृते करोतु इति प्रप्रथमसाधनं। द्वितीयसाधनमस्ति मत् परमः इति। मत्परमः अर्थं किम्? अहं कर्म करोमि, किन्तु लक्ष्यमस्ति परमात्मायाः सम्प्राप्ति, परमात्मा प्राप्ति एव इति मत्परमः। तदनन्तरं मद्भक्तः। मद्भक्तः इत्युक्ते अन्य किमपि नास्ति, अन्य देवः किमपि नास्ति, परमात्मा एव अस्ति इति भक्ति प्रेम आराधना सर्वम्। अत्र किमस्ति? अत्र लोके किमपि पश्यन्तु, कोऽपि पश्यन्तु, कापि पश्यन्तु, परमात्मा इति चिन्तनम् आवश्यकम् इति। अनन्तरं संगवर्जितः। एतत् बहु दुर्लभमस्ति। संगम् इत्युक्ते समाजं ममकारं। संगम् इत्युक्ते ममकारम् इति। ममकारं त्यक्तव्यम्। एतत्तु बृहत् विषयमस्ति। अस्माकं मानवाः तु
ममकारकारणातेव जीवन्ति। मम गृहं, मम पुत्रः, मम पुत्री, कोऽपि नास्ति चेत् मम शरीरं, मम सौन्दर्यं सर्वं ममकारमेव। अत्र वदति सङ्गवर्जितः। ममकारं विना ममकारं जीवनं जीवितव्यं, जीवनं यापनीयम् इति वदति। अत्र सङ्गवर्जितः। अत्र एकम् उदाहरणमपि ददाति। बृन्दावने गोः प्रातःकाले कृष्णस्य प्रति धावति। कारणं किं? दुग्धं दातुं धावति। तस्य वत्सः अपि अस्ति अत्र, किन्तु प्रप्रथमं तु कृष्णस्य प्रति गच्छति। यावत् प्रेम्णा जीवितं जीवितव्यम् इति अत्र चतुर्थं। पञ्चममस्ति सर्वभूतेषु निर्वैरः। सर्वभूतेषु, सर्वप्राणिषु बहवः जनाः सन्ति, प्राणिः सन्ति। प्राणिषु निर्वैरः, वैरं न कर्तव्यम्। अत्र वदति कोऽपि उपकारं करोति, तत्र तु वैरं न भवति, किन्तु कोऽपि अपकारं करोति, अपकारं करोति चेदपि वैरं न कर्तव्यम्। प्रेम्णा प्रेषितव्यम्, प्रेम्णा वार्तालापं कर्तव्यम् इति पञ्चमम्। एतानि पञ्च साधनानि अनुसरणं कुर्मः चेत् मत्कर्मकृत्, मत्परमः, मद्भक्तः, सङ्गवर्जितः, सर्वभूतेषु निर्वैरः। एतानि पञ्च साधनानि अनुसरणं करोतु, मां प्राप्तुं शक्नोति इति। अत्र शङ्करभगवत्पादः सर्वे जानन्ति खलु? शङ्करभाष्यं, शङ्करभाष्यम् इति अस्ति। सः वदति एतानि पञ्चानि साधनानि अनुसरणं कुर्मः चेत् भवान् तु परमात्मा एव। एकमेकं संगं त्यजतु, ममकारं त्यजतु, अहंकारं त्यजतु। कथं? निर्वैरः भवतु। कथं निर्वैरः? अस्तु, एतदस्ति अद्यतन भगवद्गीता प्रेषणम् अस्ति। अद्य अहं प्रेषितवान्। अस्तु, धन्यवादः। अर्धघण्टापर्यन्तम् अहं वार्तालापं कृतवान्। अत्र एकं विषयमपि पश्यन्तु। अहं तु किमपि नूतनपदस्य प्रयोगं न कृतवान्। यत् वयं 10 संभाषणशिबिरे पठितवन्तः, तेषाम् उपयोगं कृत्वा एव अहं मम संभाषणं कृतवान्। अहम् एवं वक्तुम् इच्छामि, किञ्चित् अभ्यासं प्रतिदिनं करोति चेत् सम्यक्तया संस्कृतमाध्यमे प्रवचनं कर्तुम् अपि शक्नुवन्ति भवन्तः सर्वे। सुलभतया कर्तुं शक्नुवन्ति। अस्तु, किन्तु अत्र लघु लघु वाक्यानि, प्रारम्भसमये लघु लघु वाक्यानां प्रयोगं करोतु, उपयोगं करोतु। लघुवाक्यम् इत्युक्ते पदत्रयं वा पदचतुष्टयं वा उपयोगं करोतु, वार्तालापं करोतु इति। अस्तु, धन्यवादः। आगच्छन्तु। अत्र प्रतिस्पन्दना कर्तुं शक्यन्ते। अत्र संस्कृतवाङ्मयविषये
यत् अहम् उक्तवान् तस्य विषये प्रतिस्पन्दना दातुं शक्नोति, नो चेत् किमपि नूतनविषयं स्वीकृत्यापि वक्तुं शक्नुवन्ति। अस्तु। మహోదయ శంకరుల జీవితం తెలుసుకోవాలని ఉంది కానీ అది శంకరుల జీవితం గురించి తెలుసుకోవాలని ఉంది, కాకపోతే సంస్కృత మాధ్యమం మార్చింది. జగద్గురు శంకరాచార్యస్య జీవనం आम् ज्ञातुमिच्छामि। अत्र प्रारम्भं कुत्र प्रारम्भं कथं चलति इति ज्ञातुमिच्छामि। उत्तमम्। अत्र एकं चलनचित्रम् अस्ति, जानाति वा? शंकराचार्य महोदय संस्कृत दृष्टवान् चलनचित्रम् अस्ति। आदिशङ्कराचार्य पश्यन्तु, तत्र सर्वम् अस्ति। अत्र तेलुगु चलनचित्रं नास्ति, तेलुगु माध्यमे अपि अस्ति खलु? तेलुगु माध्यमे अपि अस्ति। अहं तेलुगु माध्यमे दृष्टवती। कः नटनं कृतवान्? श्रीराम पाटल पाड्यातनु श्रीराम నటనం కహ కృతవాన్? అతనే హీరోగా వేసినట్టు గుర్తున్నారు. సిరివెన్నెల హీరో ఏతత్ నాస్తి, అన్యత్ అస్తి. ఆదిశంకరాచార్య సంస్కృతమేవ మహోదయ अस्ति। यूट्यूब माध्यमे अस्ति वा महोदय? आम् आम्, यूट्यूब मध्ये अस्ति। शंकराचार्य संस्कृत मूवी इति प्रयत्नं करोतु, तत्र अस्ति। एतत् पश्यन्तु। अत्र तेलुगु माध्यमे तु स नास्ति, सम्यक् उत्तमचलनचित्रमस्ति। अहं तु माधवीय शङ्करविजयं पुस्तकं ग्रन्थं एकवारं पठामि। అందులో నాకు అర్థం కాదంటే ఆయన కాలం ఎప్పుడు అనేది, ఆయన ఎప్పుడు కరెక్ట్ అంటే ఆయన కాలం ఎప్పుడు అనేది నేను నిర్ణయించలేము అన్నట్టుగా రాశారు దాంట్లో. అసలు ఎలా తెలుసుకోవాలి అని క్రీస్తు పూర్వం క్రీస్తు శకం ఇలా చెప్తారు కదండి, అందుకని నాకు తెలియక దాన్ని ఎలా అనేది అన్వయించుకోలేకపోతుంది. అస్తు. अन्य कोऽपि वक्तुमिच्छन्ति चेत् कृपया आगच्छन्तु। मम सम्भाषणाभ्यासं तु अभवत्। महोदय, सर्वेभ्यो नमस्कारः। अहं वदामि, आप अनुमति प्राप्त ददातु। नमस्कारः, अनुमतिं ददातु। धन्यवादः। अद्य नवरात्रि चलन्ति, अद्य षष्ठमदिनमस्ति। रामः नवरात्रि चलन्ति, అందువల్ల అంటానికి ఏమన్నారు సంస్కృతంలో? तत्कारणात् अहं रामायण कथा शृणोमि। उत्तमम्। अयोध्यायां दशरथः नाम राजा आसीत्। अत्र शृणोमि नास्ति,
శ్రావయామి శ్రావయామి महोदय श्रुतवती न महोदय शान्तिश्री महोदय किं वक्तुम् इच्छन्ति रामायणकथा अहं पठितवती तत्र अहं श्रावयामि इति వినిపిస్తాను అంటానికి श्रावयामि శ్రావయామి शृणोमि विंटानु श्रावयामि శ్రావయామి अस्तु। రామాయణ కదా శ్రావయామి Hmm. అయోధ్యాయాం దశరథः నామ రాజా ఆసీత్ Hmm. తస్య తిస్రాः భార్యా సంతి Hmm. ताः क्रमेण कौसल्या कैकेयी सुमित्रा च एतासु भार्यासु 4 पुत्राः सन्ति एतासु भार्यासु अर्थं किम् వాళ్ళకి ఆ భార్యలకి అని అర్థం Hmm. 4 పిల్లలు ఉన్నారు अस्तु प्रथमः रामः कौशल्यायाः पुत्रः Hmm. द्वितीयः भरतः कैकेय्याः पुत्रः तृतीय चतुर्थौ लक्ष्मण भरतौ सुमित्रायाः पुत्रौ रामः पितुः आज्ञया वनम् अगच्छत् Hmm. तेन सह लक्ष्मणः सीतया सह अगच्छताम् Hmm. रावणो नाम राक्षसः सीताम् अहरन्त् Hmm. सः तां लङ्कानगरे अस्थापयत् Hmm. रामः कपिराजेन सुग्रीवा हनुमता च सख्यम् अकरोत् हनुमान् समुद्रं उल्लङ्घ्य लङ्कायां सीताम् अपश्यत् वानराः समुद्रे सेतुं अबध्नन् అంటే కట్టారు సేతుం వంతెన అబధ్నన్ కట్టారు రామః లంకాం గత్వా సర్వాన్ రాక్షసాన్ రావణం చ చంపారు జగాన్ అంటే చంపారు తతః मारितः అంటే సంస్కృతం వధించారు అని అర్థం వస్తుంది అంటే జగాన్ అంటే వధించారు తతః రామః సీతయా సహ అయోధ్యాయాం ఆగచ్చन्तः అయోధ్యాయాం రామस्य పట్టాభిషేకः అభవత్ ధన్యవాద్ మహోదయ उत्तमं धन्यवादः धन्यवादः महोदय अस्तु उत्तमम् अत्र सर्वेषाम् उपयोगार्थम् अत्र बहवः नूतनपदानि सन्ति किञ्चित् वदन्तु యాక్చువల్లీ అదే చెప్పాను వధించారు అంటానికి అజాయంత్ నేను సారీ జగాన్ వధించారు అట అంటే భవతి కుత్రతः
कुत्र पठितवती? मम स्नेहिताः कदा अहं आन्लैन् आन्लैन् माध्यमेन अहं प्राप्तवती अस्तु। छोटस कथा, रेषीयत लघुकथा। लघुकथा। अस्तु, उत्तमम्। अत्र वयं पठितवन्तः अभवत् इति। अभवत् इति भूतकालक्रियापदं खलु। तावदेव अत्र बहूनि पदानि सन्ति। भवत्याः कथा मध्ये वक्तुं शक्नोति वा पुनः एकवारम्? एतानि पदानि एव वदन्तु, क्रियापदानि। अद्य वदतु वा महोदय न, वदामि वा? वदामि वा? वदन्तु। एतत् कथे एतत् कथे राजा आसन्, वो भी क्रियापदम्। अजायन्त, पुत्राः अजायन्त, क्रियापदम्। अगच्छत्, वनम् अगच्छत्, क्रियापदम्। अकरोत्, स्नेहम् अकरोत्, क्रियापदम्। रावणराक्षस सीताम् अहरन्त, क्रियापदम्। अहरन् क्रियापदम्। अस्थापयत्, लङ्कानगरे, क्रियापदम्। लङ्का, समुद्रम् उल्लङ्घ दाटटं, क्रियापदम्. अंड सेतु अबध्नन्, क्रियापदं। वंतन कट्टारु, अबध्नन् बहुवचनं। क्रियापदम्। आसीत् अस्ति खलु। आसीत् बहुवचनं किम्? आसीत् आसन् महोदय। आसन्। एवमेव अबध्नन् बहुवचनम्। अस्तु, उत्तमम्। अत्र किञ्चित् सूचनार्थमेव। अस्तु, धन्यवादः। अनन्तरं कल्याणी महोदय, नमस्कारः। नमस्कारः गुरु महोदय, सर्वेभ्यो नमस्कारः। वदन्तु। आद्य अस्माकं नगरे उगादि श्रीरामनवमी च उत्सवः अस्ति। अहम् इम्ली ओदनं पचामि। अद्य समये पञ्चादशोन नववादनम् अस्ति। अद्य अहम् एकहास्यं वदामि। अहं गतमासे अहं 20 संवत्सरपूर्वे अहं चेन्नै नगरे वसामि। तस्मिन् समये अहं HCL टेक्नोलॉजीस् कार्यालये कार्यं करोमि। अहं तस्मिन् समये तमिळ् न जानामि, आद्य तमिळ् न जानामि, तस्मिन् समये न जानामि। किन्तु अहं मम मित्रं पृच्छति, द्विवाक्यं मम कृपया शिक्षतु। तदनन्तरम् अहं पुष्पाणि क्रयणाम्
आपणं गच्छति, आपणं गच्छामि, गतवती, गतवती, अहं पृच्छति, सा महिला तमिळ् भाषे वदति, अहं तमिळ् न जानामि इति वाक्यम् अहं तमिळ् तेरियादु, अहं वदति, सा महिला वदति, तमिळ् तेरियादु, भवती तमिळ् न जानामि वदति, किन्तु न जानामि तमिळ् भाषे वदति, तत् सा महिला वदति, अहं वदामि, अदु मट्टुं तेरियुम्, अहं एकवाक्यं जानामि तमिळ् मध्ये वदति, सा महिला वदति, द्विवाक्यं वदति, भवती द्विवाक्यं वदति, तमिळ् न जानामि वदति, किं तत् अहं वदति, द्विवाक्यम् अहं जानामि, सर्वे महिलानि हसति, मम पश्यामि सर्वे महिला हसति, इत्युक्ते अहं वदामि, भाषे भाषा सम्पूर्णं ज्ञातवान् उत्तमम्। अस्तु महोदय। अस्तु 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 उत्तमम्। अस्तु, अत्र एकमेव अहं दृष्टवान्, बहु भूतकालस्य प्रयोगम् आवश्यकम्। पृष्टवती, उक्तवती इति। अत्र किं भवति, वदतु इति पदस्य किञ्चित् भूतकालं कष्टं भवति, उक्तवान्, उक्तवती, वदति, किन्तु अत्र अहं तु वदामि, दोषमेव वदितवान्, वदितवती इति, किन्तु प्रयोगं करोतु। अत्र ज्ञानम् आवश्यकं, भूतकालं वक्तव्यम् इति। अतः वदितवान् एकवारं वदति चेत् तदनन्तरम् उक्तवान्, उक्तवती इति आगच्छति। नो चेत् प्रश्नं कृतवान्, प्रश्नं कृतवती इति वदतु। अस्माकं करोति, करोति, करोमि, कुर्मः, तदनन्तरं करिष्यति, करिष्यामि, करिष्यन्ति, अनन्तरं कृतवान्, कृतवती, उपयोगं करोतु। अभ्यासं, किञ्चित् अभ्यासं, पुनः पुनः वदति चेत् अभ्यासं भवति। अस्तु, अहं तु यदा अहं संस्कृतमाध्यमे वदामि, यदा वयं क्रियापदं सम्यक् रूपेण न जानामि, तस्मिन् समये अहमपि करोमि, करोति, उपयोगं करोमि, सुलभं भवति, दोषं नास्ति। अस्तु, धन्यवादः। धन्यवादः महोदय। अनन्तरं अहं वदामि महोदय। महालक्ष्मी महोदय। नमः सर्वेभ्यः। मम ग्रामस्य नाम विनुकोण्डा अस्ति महोदय। विनुकोण्डायाः मूलनाम अस्ति श्रुतगिरिः। किमर्थं श्रुतगिरिः इति वदामि अद्य। रामः, लक्ष्मणः, सीता च अरण्यवासं कर्तुं तत्र आगतवान्। अस्मिन् समये रामः सीतायाः कृते मृगम् आनेतुं गतवान् बहिः। किन्तु रामः न आगतवान्, बहु समयानन्तरमपि न आगतवान्। अतः लक्ष्मणः अपि
गन्तुम् उद्युक्तवान् लक्ष्मणः सीतां प्रति एवम् उक्त्वा लक्ष्मणरेखां रचितवान् अपि रेखायाः बहिः न आगच्छतु इति उक्त्वा लक्ष्मणः अपि गतवान् तस्मिन् समये रावणः आगतवान् लक्ष्मणस्य गमनानन्तरं रावणः आगतवान् वञ्चनेन सीतायाः हरणं कृतवान् प्रायः वञ्चनया सीतायाः हरणं कृतवान् एतत् सर्वं जटायुः नाम पक्षी अत्र दृष्टवान् जटायुः रावणं अनुसरणं रावणस्य अनुसरणं कृतवान् रावणः जटायुं दृष्ट्वा जटायोः पक्षौ पतितवान् जटायुः तस्मिन् समये हा राम हा लक्ष्मण इति उक्त्वा पतितवान् यस्मिन् प्रदेशे जटायुः पतितवान् तत्र एकः पर्वतः आसीत् पर्वतस्य नाम श्रुतगिरिः यः गिरिः जटायोः रोदनं श्रुतवान् सः गिरिः गिरोः नाम तस्य गिरोः नाम श्रुतगिरिः इति कथा अस्ति श्रुतगिरिः कालक्रमेण तेलुगु भाषायां विन्नकोण्ड इति विन्नकोण्ड कालक्रमेण विनुकोण्ड इति परिवर्तनम् अभवत् उत्तमं सम्यक् विन्नकोण्ड अस्तु अत्युत्तमं धन्यवादः महोदय आम् अनन्तरं कोऽपि महोदय नमस्कारः नमस्कारः श्रीवल्ली महोदय अहम् एक घटनावर्णनं कर्तुम् इच्छामि ये घटना अहं वाट्साप् माध्यमे प्राप्तवती एतत् घटना छात्राः UKG छात्राः नाटकं प्रेषितवन्तः हिरण्यकश्यप प्रह्लाद नाटकं प्रेषितवन्तः इति किञ्चित् हास्यम् अभवत् अहं वक्तुम् इच्छामि इति घटना वक्तुम् इच्छामि आं महोदय हिरण्यकश्यपः प्रह्लादेन अडुगुतार पृच्छति प्रह्लादेन पृच्छति नारायणः कः अभवत् प्रह्लाद उक्तवान् नारायणः सर्वं भवतु इति स्तम्भेनापि भवतु उक्तवान् महोदय भवति
हिरण्यकस्प ये अभिनयं कर्तुं छात्राः 5 वर्ष बालकाः हिरण्यकस्पः सम्यक् वाक्यानि చెప్పాడు वाक्यानि उक्तवान् सम्यक् रूपेण उक्तवान् अतः गदेन स्तम्भं ताडितवान् स्तम्भेन ताडितवान् स्तम्भस्य नारसिंहस्वामी रूपेण एकः పెద్ద లంబ एकः उच्चकक्षा छात्र नरसिंहरूपेण आगच्छत తెలుగులో ఏమంటారు మహోదయ? తెలుగులో ఏంటంటారు? మహాన్ కక్ష అంటే గొప్ప అని వస్తుందేమో అని అలా. కక్ష అంటే ఏంటి అక్కడ? క్లాస్. పెద్ద క్లాస్ పిల్లవాడు నరసింహ రూపం వేశాడని చెప్పబోతుంది. అస్తు అస్తు. నరసింహ రూపేణ ఆగచ్చత. హిరణ్యకశిప నరసింహ రూపేణ నరసింహ రూపం దృష్ట్వా భయకంపిత అభవత్. భయకంపితః అభవత్. ఎందుకంటే అక్కడ ఎవరు? హిరణ్యకశ్యపః భయకంపితః. మనం అనుకున్నాం కదా, అదేంటది? రామః సుందరః అస్తి, బాలికా సుందరీ అస్తి. అట్లాగే అక్కడ విశేషణం అది. హిరణ్యకశ్యపః భయకంపితః ఆసీత్. అస్తు. ఆసీత్ అభవత్ నాస్తి. ఆసీత్. భయకంపితః ఆసీత్. హిరణ్యకశిపః భయకంపితః ఆసీత్. అంబా అంబా ఘోషిత రోదనం కృతవాన్. నాటకేన సర్వం హసితం ఆగచ్చత్. అహమపి పశ్యామి వాట్సాప్ मध्ये वीडियो अहमपि पश्यामि. अस्तु. वाट्सप् मध्ये वा? वाट्सप् मध्ये वीडियो अस्ति वा? वीडियो आगच्छति. कन्नड राष्ट्रे आसीत्. एतत्तु संस्कृतं वा कन्नड भाषायां वा? कन्नड भाषायां. कन्नड भाषया. अस्तु. एवं चेत् वयं संस्कृतभाषया कर्तुं शक्नुमः वा? प्रयत्नं करोमि. अवश्यं कर्तुं शक्नुमः. प्रयत्नं कुर्मः. प्रयत्नं कुर्मः. अस्तु. उत्तमं महोदय. धन्यवादः. नमस्कारः. धन्यवादः. अस्तु. अनन्तरं नमस्कारः महोदय. नमस्कारः. माधवीलता महोदय, कथमस्ति? सम्यक् अस्मि. अद्यैव अवकाशः प्राप्तवती. चिन्ता नास्ति. अहम् एका लघुकथां वदामि. पञ्चतन्त्रकथा अस्ति. एकः द्विजः अस्ति.
त्रयः धूर्ताः। द्विजः ब्राह्मणः ग्रामतः एका अजां स्कन्धे निधाय गच्छति। अ, अ, गच्छन् अस्ति मार्गे, तत्समये एकः त्रयः तिसृ धूर्तेषु एकः वदति तत् अजा नास्ति, तत्तु शुनकमस्ति इति। सः सर्वे जानाति इति प्रयत्नमेव संस्कृतभाषया। सः ब्राह्मणः वदति एतत् अजा एव अस्ति, शुनकः नास्ति इति। किञ्चित् दूरं मार्गे किञ्चित् प्रयाणं कृत्वा गच्छति। अनन्तरम् अन्यः भूतः अपि आगच्छन् सः वदति सः शुनकमेव अस्ति, अजा न। तत्समये अपि सः द्विजः वदति एषा अजा एव अस्ति, शुनकः न। तृतीयः धूतः किञ्चित् कालानन्तरं तृतीयः धूतः अपि एवमेव वदति। तत्समये ब्राह्मणः किञ्चित् आलोचनं कृत्वा सः किञ्चित् आलोचनं कुर्वन् अस्ति। तत्समये सः उद्देश्य तु त्रयः अपि एषा शुनकः एव वदति, अहमेव अजामिति चिन्तयामि, अतः एषा अजा न शुनकः एव स्मृत्वा ताम् अजां तत्र వదిలేసి అనడానికి त्यक्त्वा गच्छति। एतदेव कथा। ధన్యవాదాలు. బాగుంది. धन्यवादः। कथा समाप्ता। कथा समाप्ता। अस्तु, उत्तमम्। अस्तु, अनन्तरम् एक श्लोकं वक्तुमिच्छामि। अर्थात् न जानामि। अर्थं न जानामि। अर्थं न जानामि। वदतु वदतु महोदय। अहं वदामि वा? अहं श्लोकं वदतु, भवन्तः अर्थं। अहं श्लोकं वदामि। अहं श्लोकं वदामि। भवान् भवान् अर्थं वदतु। अर्थं वदतु। अस्तु, प्रयत्नं करोमि। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दस्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुराहस्य भवति। धन्यवादः महोदय। कुत्र दृष्टवान् एतत्? सौन्दर्यलहरी ग्रन्थे शङ्कराचार्य विरचित सौन्दर्यलहरी ग्रन्थे त्रीणि श्लोकः। सौन्दर्यलहरी। कृपया श्लोकं महोदय। सर्वे मिलित्वा कुर्मः वा? आं महोदय।
द्रष्टुं शक्नोति वा? महोदय। अस्तु, प्रयत्नं करोतु, चिन्ता नास्ति। తెలుగులో అయితే చెప్పగలుగుతాను గురుగారు, సంస్కృతంలో చెప్పడం రాదు. संस्कृतमाध्यमे प्रयत्नं कुर्मः। महालक्ष्मी महोदय, अविद्यानाम् अंतस्तिमिरं హరి ఓం. గురుగారు ఆ, సరిగా వినిపించలేదు. अस्तु अस्तु अस्तु। अविद्यानाम् अंतस्तिमिरमिहिरद्वीपनगरीं जडानां चैतन्य स्तबक मकरंद श्रुतिझरीं दरिद्राणां चिंतामणि गुणनिका जन्म जलधौ निमज्ञानां दंष्ट्रः मुररिपु वराहस्य भवति इति। మహోదయ. గురుగారు ఈ దేవనగరి లిపి చూడంగానే చదవాలంటే ఎలాగో అనిపిస్తుందండి, కానీ అలవాటు చేసుకోవాలి మేము. సత్యం సత్యం. ముందు అసలు సంస్కృతం అంటే అసలు ఈ లిపి చూడంగానే భయం వేసేది, మీరేమో తెలుగులో చెప్పి సులభం చేశారు. అవునవును, అంటే నేను కూడా అదే తోవలో ఉన్నాను కాబట్టి నాది అదే పరిస్థితి. నాకు కూడా దేవనాగరి రాదు, ఏదో చిన్నప్పుడు హిందీ చదివాము కానీ అదే తప్ప తర్వాత ఇంక చదవలేదు కాబట్టి ఇప్పటికి కూడా నాకు ఇబ్బందేను, కానీ పర్వాలేదు, కొంచెం రాయడం నేర్చుకోవడానికి ప్రయత్నం చేస్తున్నానండి నేను. అవిద్యానాం అంతఃతిమిరం అవిద్యానాం ఇది బహువచన పదం అస్తి. విద్యా విద్యా వయం జాनीमः, విద్యా ఇత్యుక్తే పఠనం నాస్తి, విద్యా ఇత్యుక్తే జ్ఞానం. అత్ర అవిద్యా అజ్ఞానం ఇతి. అత్ర అవిజ్ఞానః రామः కృష్ణः గోవిందः एवमेव అవిద్యానः. విజ్ఞానం నాస్తి సహ అవిజ్ఞానः, యస్య విజ్ఞానం నాస్తి సహ అవిజ్ఞానः. అనంతరం అవిజ్ఞానాం ఇతి అవిద్యానస్య అవిద్యానాం బహువచనం. అవిద్యానస్య అవిద్యానః అవిద్యానస్య అవిద్యానాం ఇతి బహువచనం భవతి. అవిద్యానస్య అంతస్తిమిరం, అంతః అంతః అర్థం కిం? చివరి. మన అంతరం, మన మనస్సు. అంతః అంతే నాస్తి, అంతే ఇతి ఎట్ ద ఎండ్, అంతే నాస్తి. అంతః అంతఃపురం, అంతఃకరణం. మన మనస్సులో అంతఃకరణం. అంతఃతిమిర, తిమిరం ఇతి పదస్య అర్థం కిం? అంధకారం. అంధకారः. అంతఃతిమిరం, అంతఃతిమిరస్య అర్థం కిం? మనో అంధకారం. తిమిరం అంతః అస్తి, యత్ తిమిరం అంతః అస్తి తత్
అంతస్థిమిరం. అవిద్యానాం అంతస్థిమిరం. అజ్ఞానానాం జ్ఞానం నాస్తి. ఏ జనాః అజ్ఞానాః భవంతి తేషాం అంతః అంధకారః అంధకారః ఇహిరద్వీపనగరీం. ఇహిర అహం న జానామి కిమస్తి. సూర్యనామ ఇది మిహిర. అత్ర అంతస్థిమిరం ఇతి అస్తి ఖలు. మిహిర సూర్యనామ మిహిర అస్తు కింటు అత్ర మిహిర నాస్తి. అంతస్థిమిర అంతస్థిమిరం అత్ర ఇహిర భవతి. తత్ మిహిర నా భవతి. అహం న జానామి. ద్వీపనగరీం. ద్వీపం వయం జాनीमः. నగరీం నగరం ఇతి. నగరీం ఇత్యుక్తే నగరే ఇతి. ద్వీపనగరీం. జడానాం అత్ర అవిద్యానాం అజ్ఞానినానాం ఇతి. జడానాం చైతన్య అస్తు. అహం తు వక్తుం న శక్నోమి. అత్ర నూతన పదాని అపి సంతి. అహం కిం కరోమి ఆగామి రవివాసరే అహం ప్రయత్నం కరిష్యామి. కోపి వక్తుం అనుమతి దదాతు. అవశ్యం. వదంతు ప్రయత్నం కర్తుం. ఆం కరోతు మహోదయ. ఉత్తమం. అవిద్యానాం అంతఃస్థిమిర మిహిర ద్వీపనగరి. అవిజ్ఞానాం అజ్ఞానులు అవిజ్ఞాః అస్తున తత్ర మది అంధకారः అస్తి. తత్ర అతః అంధకార శమయతి మిహిర ద్వీపనగరి సూర్యనగరి ఐవ సూర్యనగరి వలె లలితా పరమేశ్వరి అస్తు. మిహిర ద్వీపనగరి. ఉత్తమం, అవగతం. అత్ర జడానాం అర్థం మూఢ జన అంటే కోపి రసం న భవతు. మతేన జడం న భవతు. జనానాం చైతన్య స్తబక మకరంద శృతిఝరి. చైతన్య రూపై లలితాంబిక. చైతన్య రసం స్తబక మకరందం. స్తబక పూగుత్తి. అస్తు. స్తబక మకరందం శృతిఝరి. శృతి ఝరి వాటర్ ఫాల్. ఝరి వాటర్ ఫాల్ లాగా శృతి. దట్ చైతన్య రసం శృతి జరి ఏవ ప్రవహతు జడానాం మదిం లలితాంబిక. జరీ ఇవ. ఇవ అంటే వలే. జరీ ఇవ ప్రవహవతు. దరిద్రాజనానాం చింతామణి గుణనికా ఇవ. చింతామణి అర్ధ మణి అస్తి ఖలు. మణి అస్తి ఖలు. చింతం ఏది కోరుకుంటామో అది ఇస్తుంది. చింతామణి గుణనిక. జన్మ జలధౌ.
జలధౌ ఈ భవసాగరమేన జన్మ జలధౌ భవసాగరమేన నిమగ్నానాం నిమగ్న జనానాం దంష్ట్రః వరాహరూపేణ దంష్ట్ర భవతు న దంష్ట్ర ఇవ వరాహ రూప దంష్ట్రేణ ఉత్థితవతి అలా వరాహ రూపంలో దంష్ట్రలతో హరి భూమి జలస్య ఉత్థితః దరిద్రజనానాం జన్మ జలధౌ భవసాగరస్య ఉత్థితవతి. అస్తు ఉత్తమం. రాష్ట్రం మురరిపు వరాహస్య భవతి. उत्तमं महोदय. धन्यवादः. अस्तु धन्यवादः. अतः अत्र किमस्ति, प्रथमवाक्यं तु अज्ञानानाम् अविद्यानां मनसि, अत्र अविद्यानाम् इत्युक्ते अज्ञानानाम् अज्ञानिनः भवन्ति, तेषां मनसि अंधकारः भवति. तस्य अंधकारस्य प्रति सूर्यदेव इव प्रकाशं ददाति, माता प्रकाशं ददाति. अत्र नगरीम् एतत्तु एकं पदमेव, नगरीम्. अत्र माता अस्ति, माता नगरी इव अस्ति इति, द्वीपनगरी इव अस्ति इति. अनन्तरं जडानाम् इत्युक्ते जनाः चलनं नास्ति, ते जनाः. अत्र पाषाण तादृश जनाः. पाषाणं कथं भवति? पाषाणं शिलाखण्डं कथं भवति? पर्वतं कथं भवति? पर्वतम् अचलनं भवति, चलनं न भवति. एतदस्ति जडपदार्थम् इति. अत्र जडानां चैतन्यं, जडानां मनसि चैतन्यं मकरन्दश्रुतिझरीम् अमृतम्. हरि ओम्. अस्तु, मकरन्दश्रुतिझरीम्. अत्र श्रवणं वा, मातायाः नामस्मरणं मकरन्दम् इव अस्ति इति अर्थं वा महोदय, श्रीवल्ली महोदय? महोदय, माता मकरन्दं श्रुति वेदं श्रुति न జడానాం వాళ్ళు జనులు చైతన్యం లేని వాళ్ళ యందు మకరం అంటే పూ మకరందములు యొక్క అమృతమును ప్రవహింపజేస్తుంది వాళ్ళ మది యందు అని. శృతి ఝరీం. అస్తు. అనంతరం అది మొట్టమొదట అది నీ పాదకమలంలో పరాగ రేణువు లోపల అజ్ఞానమున్న చీకటితో ఉన్న వారికి సూర్యుడు ఉదయించడు పట్టణము వంటిది అని చెప్పి రాశారండి. మొదటి ముందు ఒక పద్యం ఉన్నది మహోదయ, తని అంశం పాంసం, దానికి ఇది కంటిన్యూగాను చెప్తారు, లేదంటే విడిగాను చెప్పుకోవచ్చు అన్నమాట. అదే వల్లి మహోదయ एवं मल्लीश्वरी महोदय अपि अत्र अस्माकं ध्येयं तु संस्कृतसम्भाषणम्. अस्तु. अत्र एकः विषयः महोदय, भवती इति देवीम् उद्दिश्य, रैट्? सो द्वीपनगरी श्रुतिझरी प्रथमा विभक्त्याम् एव. सत्यं सत्यम्. आम् महोदय. भवती इति सम्बोधन, भवती. एवमेव अत्र नगरीम् अत्र चिन्तयन्तु, अस्माकं श्लोकानि सन्ति खलु, श्रीरामदूतं मनसा स्मरामि. एवमेव
నగరీం झरीं జలధౌ एतानि सर्वाणि अपि विशेषणपदानि मातायाः प्रति विशेषणपदानि महालक्ष्मी महोदय सत्यं वा आं महोदय द्वीपनगरी श्रुतिझरी गुण चिन्तामणि गुणानिका एतानि पदानि देव्याः विशेषणपदानि स्त्रीलिङ्गपदानि सर्वाणि स्त्रीलिङ्गपदानि ద్వితీయ విభక్తి వస్తుందండి జరీం అంటే ద్వితీయ విభక్తి అందుకని అవి ప్రథమ విభక్తిలో ఉండాలనుకుంటాను సార్ అహం చింతయామి అత్ర కుతః భవాన్ ఏతం శ్లోకం స్వీకృతవాన్ మల్లీశ్వరి మహోదయ చెప్పండి గురుగారు. కుతః స్వీకృతవాన్ సౌందర్యలహరి అది సౌందర్యలహరి సౌందర్య అక్కడి నుంచి కాదు మేడం సౌందర్యలహరి నగరీం ఝరీం ఇక్కడ నగరీమే వస్తుంది. నగరీం అనేది ఇప్పుడే చూస్తుంది. अत्र महालक्ष्मी महोदये अत्र द्वितीयविभक्ति आगच्छति खलु अत्र नगरीम् अहं प्रणमामि झरीम् अहं झरीं మహోదయ నగరీం రాదు మహోదయ నగరీనే ఉన్నది మహోదయ. అంటే పుస్తకంలో అలా ఉందండి. సాంస్కృతిక చెప్పారు నగరీం అని చదవమని చెప్పారు, అందుకే నేను అలాగే రాస్తాను. अस्तु अत्र चर्चा मास्तु, चिन्ता विषयं नास्ति. आगामि रविवासरे पुनः एकवारम् अहमपि पश्यामि, दृष्ट्वा वयं चर्चां कुर्मः, अग्रे चर्चां कुर्मः. ధన్యవాదాలు. भवन्तः सर्वे अपि कृपया पश्यन्तु. उत्तमविषयमस्ति, ज्ञानार्थम् उत्तमविषयमस्ति. स्वीकरोतु, स्वीकृत्य वयम् अग्रे पश्यामः. अस्तु अस्तु महोदय, धन्यवादः. अस्तु क्षम्यतां महोदय, किमर्थं किमर्थं ఇబ్బంది పెట్టాను కానీ. न न न उत्तमविषयमस्ति. अत्र अस्माकं लक्ष्यं तु एवमेव खलु, संस्कृतविषयं किमपि स्वीकृत्य संस्कृतेन सम्भाषणं कुर्मः, संस्कृतं शृणुमः. अत्र वक्तुं किञ्चित् कष्टमस्ति, चिन्ता नास्ति, शृणोतु, आगामि रविवासरे वदतु. ఇప్పుడు ఇక్కడ మన లక్ష్యం ఏంటంటే వీలైతే మాట్లాడడం, అభ్యాసం చేయడం, వీలు కాకపోతే వినడం, మళ్ళీ వారంకి అభ్యాసం చేసి రావడం, మళ్ళీ వారం మాట్లాడడం, అదే కదా మన లక్ష్యం. సో అందుకని ఏదైనా పర్వాలేదు, కిమపి శ్లోకం వా కథా వా. అత్ర అస్మాకం శాంతిశ్రీ మహోదయ కథాం శ్రావితవతి, अत्र उत्तमकथा अस्ति. कानिचन नूतनपदानां परिचयमपि अभवत्. अस्तु, किन्तु एकवारं मूलश्लोकं कृपया पश्यतु महोदये. अहं चिन्तयामि द्वीपनगरी एतानि पदानि प्रथमाविभक्त्यां भवन्ति इति. अस्तु, अहमपि पश्यामि महोदय. अनन्तरम् अन्य कोऽपि वक्तुम् इच्छन्ति वा? దంస్టః అని రాశాను, ద్రంస్టా అనుకుంటాను, ఎందుకంటే అది బహువచనం ఉంటుంది కదా, దంస్టః అని రాశాను, సింగులరే వస్తుంది. అట్లా కాదు, అంటే నువ్వు ఏ పుస్తకం ఫాలో అవుతున్నావో నాకు తెలియదు, కానీ పర్సనల్లీ నేనైతే మాత్రం సంస్కృతము అంటే మాత్రం నేను తప్పనిసరిగా గోరఖ్పూర్ గీతా ప్రెస్ ఫాలో అవుతాను నేను ఇప్పుడు కూడా, ఏ పుస్తకమైనా సరే. ఎందుకంటే గీతా ప్రెస్ పుస్తకాల్లో తప్పులు ఉండవు. అది కొంటాను ఈసారి. మిగతా వాటిల్లో ఏమవుతుందంటే మిగతా వాటి అన్నిట్లోనూ కూడా తప్పులు కనిపిస్తూనే ఉంటాయి. అందుకని బెస్ట్ ఎప్పుడంటే గీతా ప్రెస్. గీతా ప్రెస్ లేకపోతే గనక మిగతా ఉన్నాయి, సంస్కృత ప్రచార సమితి, లేకపోతే సంస్కృత భారతి, ఇట్లాంటి వాళ్ళవి తీసుకోండి. అవన్నీ కూడా తప్పులు లేకుండా ఉంటాయి, అవన్నీ కూడా.
అంటే నాకు తెలుసున్నది చెప్పాను. నేను ఇవే ఫాలో అవుతాను. మొట్టమొదటిగా గీతా ప్రెస్‌లో ఉందేమో అని చూస్తాను నేను. అందులో లేకపోతే గనక దెన్ మిగతావి సంస్కృత భారతి కానీ, సంస్కృత ప్రచార సమితి అని ఒకటుంది. అది కానీ ఫాలో అవుతాను. మిగతావేవో ఉన్నాయి. ఆర్ష విజ్ఞాన సమితి ఇంకేవో ఉన్నాయి చాలా చాలా. కానీ వాటిల్లో తప్పులుంటాయి. ఇది మా మామగారు సూచిస్తే తీసుకున్నానండి. అదే విజయవాడ బాలసరస్వతి బుక్ డిపో వాళ్ళు. ఆహా! హైదరాబాద్ కాచిగూడ. అస్తు. అస్తు. సమాపనం కుర్మః వా? ఇంకెవరైనా మాట్లాడతారా? గురు మహోదయ అహం దేవస్య కృతే మాలా కరోమి. उत्तमम् अस्तु अत्युत्तमम् ఫిన్లాండ్ దేశే పుష్పాణి బహుధర అస్తి. ఏక పుష్పం 100 రూప్యः अस्ति. అహం పుష్పత్రయం ప్రాప్నోమి ఇతి మాలా కరోమి. उत्तमम् భలే భలే. कीदृश सम्यक् सम्यक् मूल्यमस्ति మూల్యం पुष्पाणि? कीदृशपुष्पाणि? अस्ति सम्यक् अस्ति। గులాబీ पाटलः పాటలः पाटलपुष्पं उत्तमम् महोदय अहं गोरख्पुर गमिष्यामि उत्तमम् दिनाङ्के। उत्तमं महोदय तत्रतः नेपाल् मुक्तिनाथ पशुपतिनाथ द्रष्टुं गमिष्यामि। उत्तमम् अत्युत्तमं महोदय कदा गमिष्यन्तु? 18 दिनाङ्के। कदा गमिष्यति महोदय मल्लीश्वरी महोदय कदा गमिष्यति కదా గమిష్యతి, ఎప్పుడు బయలుదేరుతారు అని. 18 दिनाङ्के गमिष्यामि गुरुवासरे। उत्तमम् विमानयानेन गमिष्यामि गोरख्पुर पर्यन्तं। ततः महोदय कदा प्रत्यागमिष्यति? 25 दिनाङ्के आगमिष्यामि। प्रत्यागमिष्यामि महोदय प्रत्यागमिष्यामि అంటే తిరిగి వస్తాను प्रत्यागमिष्यामि महोदय। आगमिष्यामि महोदय रोप वे कः वदति महोदय संस्कृतेन? रोप वे రోప్ వేను సంస్కృతంలో ఏమంటారు అని. గగన ప్రయాణం అని చెప్పండి. విమానయానేన ప్రయాణం. అహం గమిష్యామి. రజ్జుమార్గः. రజ్జుమార్గः. తత్ర వాతావరణం సమ్యక్ చేత్ హెలికాప్టర్, नो चेत् रज्जु मार्गेण। ओ भवती एव आयोजनं कृतवती वा किमपि प्रवास एजेन्सी माध्यमेन? स्नेहिताः 7 जनाः वयं गमिष्यामः। 7 जनाः सप्तमा किमर्थं? 7 जनाः गमिष्यामः हैदराबादतः गोरख्पुर पर्यन्तं विमानयानेन। उत्तमम् शुभं भूयात् शुभाशयाः। धन्यवादः महोदय। शुभाशयाः। धन्यवादाः सर्वेभ्यो धन्यवादाः। अस्तु ధన్యవాదాలు. अस्तु समापनं कुर्मः वा?
आगच्छन्तु। एकतामन्त्रः, तदनन्तरं शान्तिमन्त्रः। अहं गायामि महोदय। आम्। एकता मन्त्रः। यं वैदिका मन्त्रदृशः पुराणाः इन्द्रं यमं मातरिश्वानमाहुः वेदान्तिनो निर्वचनीयमेकम् यं ब्रह्मशब्देन विनिर्दिशन्ति शैवायमीशं शिव इत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्तदार्हन्निति बौद्धजैनाः सत्श्री अकालेति च सिक्खसन्तः शास्तेति केचित् प्रकृतिः कुमारः स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारम् स एक एव प्रभुरद्वितीयः। धन्यवादः महोदय। शान्तिमन्त्रः। ఎవరు చెప్తారు శాంతి మంత్రం? अहमेव वदामि महोदय। आम्। ॐ सर्वे भवन्तु सुखिनः। ॐ ॐ सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु। सर्वे भद्राणि पश्यन्तु। मा कश्चित् दुःखभाग् भवेत्। मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। ॐ शान्ति शान्ति शान्तिः। धन्यवादः महोदय। ధన్యవాదం మహోదయ. सर्वेभ्यो चैत्र नवरात्रि श्रीरामनवमी च शुभाशयाः। धन्यवादः। शुभाशयः। सर्वेभ्यः धन्यवादः। धन्यवादाः। धन्यवादः। बहुवचनेन धन्यवादाः, एकवचनेन धन्यवादः न महोदय। ధన్యవాదాలు.